नमस्ते भगिनी। ॐ श्री गणेशाय नमः। ॐ श्री गुरुवे नमः। ॐ श्री सरस्वत्यै नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अथ षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च। दक्षो विरिञ्च तनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश ददौ पितृषु स्वधाञ्च स्वाहां हविर्भुजि सती गिरिशे स्वदंशे। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावम्। यज्जन्मनि प्रमुदिताः कृततुर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः। पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम्। अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः। शक्रोत्थते शमतपोबल निस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघाय मारम्। कामो वसन्तमलया नीलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः। विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगदे मृदुहासभाजा। भीत्यालमङ्गजवसन्तसुराङ्गना वः मन्मानसन्त्विह जुषद्वमिति ब्रुवाणः। त्वौ विस्मयेन परितस्तुव तामथैषां प्रादर्शयस्व परिचारक कातराक्षीः। सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः। दत्तान् त्वया च जगृहुस्तपयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीताम्। दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन्महिमा पर्याकुलो जनिभवन्महिमावमर्षात्। एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव। दक्षस्तु धातुरतिलालनया रजोऽन्धः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत्। येन व्यरुन्धसभवत् तनुमेव शर्वं यज्ञे च वैरपिशुने यज्ञे च वैरपिशुने स्वसुताव्यमानीत्। क्रुद्धेशमर्दितमखः स तु
कृतशीर्षः देवप्रसादितहरादथ लब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते. Very good, Bhagini, very good. Only 2 places. I just want to make sure I heard it properly. Sloka 7, third pada. Sloka. दत्तान्त्वया च जगृहुस्तत्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीं ताम्. Yes, Bhagini. First time I didn't hear trapayaiva properly. And the 9th sloka, third pada. येन व्यरुन्धसभवत्तनुमेव शर्वम्. Yes, I thought I didn't hear the Dvitvam. Now I heard it. Dvitvam. Okay. Dhanyavad, Bhagini. Namaste, Bhagini. नमस्ते भगिनी। अथ षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च। दक्षो विरिञ्चतनयोत मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश दधौ पितृषु स्वदाञ्च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावम् यज्जन्मनि प्रमुदिताः कृततूर्य घोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपःसमराभिलव्यैः पर्याय निर्मित तपः समरौ भवन्तौ शिष्टैक कङ्कटममुन्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मम् त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोत ते शमतपो बलनिस्सहात्मा दिव्यांगना परिवृतं प्रजिगायमारम् कामो वसन्तमलयानिल बन्धुशाली कान्ता कटाक्ष विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयात्त जगदे मृदुहासभाजा भीत्यालमङ्गज वसन्त सुराङ्गनावः मन्मानसन्त्विह जुषध्वमिति ब्रुवाणः त्वं विस्मयेन परितस्तुवतामतैषां प्रादर्शयस्व परिचारक कातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तान् त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीं ताम् दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात्
त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोऽधः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धसमभवत्तनुमेव शर्वम् यज्ञे च वैरपिशुने स्वसुताौ व्यमानीत् क्रुद्धेशमर्दितमकस्सतु कृतशीर्षक देवप्रसादितहरा धतलब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिम् सत्वं प्रशान्तिकर पाहि मरुत्पुरेश नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते. Very good, Bhavini. Only one place, I just want to make sure I heard it properly. 7th sloka, 3rd and 4th line combined. दत्तान् त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीं ताम्. Yes, first time I didn't Swarvasi. Yes, now I heard. Dhanyawad, Bhavini. नमस्ते भगिनी. Namaste, Bhavini. अथ षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च दक्षो विरिञ्चितनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वथाञ्च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुशिवे भवन्तं नारायणं नरसखं महितानुभावम् यज्जन्मनि प्रमुदिताः कृततुर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः दैत्यं सहस्रकवचं कवचैः परीतं सहस्रवत्सरतपः समराभिलव्यैः पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवात्सीः शक्रोऽथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारम् कामो वसन्तमलया निलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विध्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगदे मृदुहासभाजा भीत्यालमङ्गज वसन्तसुराङ्गनावः मन्मासनं त्विहजुषुध्वमिति ब्रुवाणः त्वौ विस्मयेन परितस्तुवतामथैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तान् त्वया च जुगृहुस्त्रपयैव सर्वासि गर्वशमनीं पुनरुर्वशीं ताम् दृष्ट्वोर्वशीं
तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन्महिमावमर्षात् एवं प्रशान्ततर रमणीयतरावतारा त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोऽन्धः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव शर्वम् यज्ञे च वैरपिशुने स्वसुताव्यमानीत् क्रुद्धे समर्दितमखः स तु कृत्तशीर्षः देवप्रसादितहरातथलब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिम् सत्वं प्रशान्तिकर पाहि मरुत्पुरेश नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते. Very good, Bhagini, very good. Two places or three. Yeah, I will ask. Yes, just I didn't hear it properly. Second sloka, third and fourth pada. Combine. It's sorry. Third and fourth pada. Yes. यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः Pushpotkaran pravavrushur nunuvu suraughaha. Somewhere you are. प्रववृषुर्नुनुवुः सुरौघाः. Yeah. Say same thing. Yajjanmani. There is a dvitvam. Maybe in a flow I didn't get it properly. So that is okay. Yajjanmani pramuditaah. And that dvitvam. That's and seventh is one. For third and fourth. Seventh sloka. Dattan tvaya cha jugruhustrapayaiva sarvasvarvasi. 1 minute. Can you say one more time? Sorry. Dattan tvaya cha jugruhustrapayaiva. No. Ja. Yeah. Yes. That's okay. Dattan tvaya cha jagruhustrapayaiva sarvasvarvasi garvashamanim punarurvashim tam. Very good. I think I put it on a second on the sixth. Maybe I didn't. I don't know whether I heard it properly. One more time. Sixth sloka on the second pada. Either you or somebody else. Go ahead, Bhagini. Manmanasan. Sixth. Manmanasantviha jushuddhamiti bruvanaha. Yes. I think there is somebody put it on. Same thing. Eighth sloka, it's just I'm hearing it. I just wanted to make sure I heard it properly. That's all it is. Eighth one, same thing. Third and fourth pada, you are separating it or you are doing it continuously, Bhagini? Eighth sloka. Eighth one, third and fourth. You can take a break. Separate. I thought you are trying to say it third and fourth combined. You don't have to. Okay. Yeah. Evam prashanta ramani taravadarat. You can take a break. Then do the fourth sloka. I thought you are trying to do third and fourth together. Yes. Both you can. One more time is chanted. Say the third and fourth with the take a break. Okay. Evam prashanta ramaniya taravatarat tvattodhiko varada krishna tanustvameva. Very good. That's one I thought maybe you are trying to do both together, but otherwise everything is correct. Then 1 minute. Stop. Yes.